इदानीं सर्वनामविषये अस्माकं पाठः इदानीं चलति। इदानीं नपुंसकलिङ्गे सर्वनामपदानि दूरे भवति चेत् तत् तत् एकवचनं, तत् ते तानि, तत् मन्दिरं सुन्दरम् अस्ति, तानि मन्दिराणि सुन्दराणि बहुवचने, द्विवचने ते मन्दिरे सुन्दरे अथवा ते मन्दिरे स्तः, तत् मन्दिरम् अथवा तत् फलं, ते फले तानि फलानि, तत् फलं तत् फलं पतति, ते फले पततः तानि फलानि पतन्ति। समीपे भवति चेत् एतत् पुष्पम्, एते पुष्पे, एतानि पुष्पाणि, एतत् पुष्पं स्वीकरोमि अथवा द्विवचने गच्छति, द्वितीया विभक्ति एक प्रथमा विभक्ति मध्ये भवामः चेत् एतत् पुष्पम् अस्ति, समीपे एतत् पुष्पम् अस्ति, एते पुष्पे स्तः, एतानि पुष्पाणि सन्ति, एतानि पुष्पाणि सन्ति। प्रश्नवाक्यं किं किं के कानि, किं पतति, फलं पतति अथवा तत् फलं पतति, के पततः ते फले पततः, कानि पतन्ति तानि फलानि पतन्ति। अत्र किं के कानि, द्विवचने के, तत्र महिला मध्ये अपि किं भवति, का के काः, अतः के शब्दं द्वितीय वचने द्विवचने पुल्लिङ्गे स्त्रीलिङ्गे अनन्तरं नपुंसकलिङ्गे समानरूपं स्वीकरोति। स्त्रीलिङ्गे द्विवचनरूपं प्रश्नं के एव, नपुंसकलिङ्गे अपि के एव, के समानं भवति द्विवचने, किन्तु समानपदं के पुल्लिङ्गे बहुवचने भवति। अत्र द्विवचने, स्त्रीलिङ्गे द्विवचने अनन्तरं नपुंसकलिङ्गे द्विवचने समान के पुल्लिङ्गे बहुवचने भवति। के गायन्ति, ते के गायतः, एते महिले गायतः, अनन्तरं के पततः, ते पुष्पे पततः इति भवति। आरम्भकाले किञ्चित् अभ्यासः भवति चेत् भवति एव। के बहुवचने भवति चेत् तद् पुल्लिङ्गं, पुल्लिङ्गपदम्। अनन्तरं द्विवचने भवति चेत् स्त्रीलिङ्गपदमपि भवितुम् अर्हति, अनन्तरं नपुंसकलिङ्गे अपि भवितुम् अर्हति। सन्दर्भं दृष्ट्वा वयम् अवगच्छामः। अत्र फलम् इति भवति चेत् तद् नपुंसकलिङ्गे द्विवचनं, महिला इति भवति चेत् स्त्रीलिङ्गे द्विवचनम् इति वयं सन्दर्भं दृष्ट्वा एव वयम् अवगन्तुं शक्नुमः। अतः दूरे भवति तत् ते तानि, अत्र एतत् एते एतानि, प्रश्नवाक्यं किं के कानि। प्रथम सर्वनामपदानाम् अन्य एकः सर्वनामपदमपि अस्ति, अस्मद् शब्दः, अहम्, आवां, वयम्, अहं पठामि, आवां पठावः, वयं पठामः, अहं लिखामि, आवां लिखावः, वयं लिखामः। अत्र अहम् एकवचने भवति, वयं बहुवचने भवति। अभ्यासं वयं कृतवन्तः। इदानीम् आवां द्विवचने भवति, आवाम्। अत्र अहं लिखामि, आवां लिखावः, बाबा, आवां लिखावः, वयं लिखामः, वयं लिखामः इति रूपम्। अनन्तरम् अत्र मध्यमपुरुषमध्ये किं भवति,
त्वं युवां यूयं त्वं लिखसि यूयं लिखथ त्वं एकवचनं त्वं लिखसि यूयं लिखथ यूयं बहुवचनं त्वं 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 यूयं भवति त्वं लिखसि यूयं लिखथ मध्ये द्विवचनं त्वं युवां त्वं लिखसि युवां लिखथ लिखथ द्वितीयता युवां लिखथ यूयं लिखथ यूयं लिखथ द्वितीयता इति रूपं भवति स्पष्टम् इदानीं अस्मत् शब्दः वयं दृष्टवन्तः अस्मत् शब्दः इत्युक्ते अहम् आवां वयं सर्वं प्रथमाविभक्ति मध्ये अनन्तरं त्वं युवां यूयं त्वं वदसि त्वं लिखसि त्वं गायसि त्वं पुल्लिङ्गे त्वं स्त्रीलिङ्गे त्वं अतः त्वं समानं भवति महिला भवति चेदपि त्वं पुरुषः भवति चेदपि त्वम् अत्र लिखसि त्वं लिखसि बालकः लिखति त्वं लिखसि अहं लिखामि अत्र पश्यतु अन्ते श्रूयमान अन्ते विद्यमान अक्षरस्य भेदः किञ्चित् भवति बालकः भवति चेत् ति भवति बालकः लिखति भवति अनन्तरं त्वं लिखसि भवति अहं लिखामि भवति एक टेम्प्लेट् अस्ति समानं अत्र इदानीं वयं मध्यमपुरुषमपि किञ्चित् दृष्टवन्तः समानं पूर्वं वयं त्यक्तवन्तः मध्यमपुरुषे प्रथमाविभक्ति मध्ये त्वं युवां यूयं त्वं गायसि युवां गायथः यूयं गायथ वयं किं कुर्मः तस्मिन् स्थाने भवान् भवति इति प्रयोगं कुर्मः भवान् इति यदा प्रयोगः भवति तदा तद् मध्यमपुरुषे न भवति तद् प्रथमपुरुषवाक्यं भवति भवान् पठति एव भवति त्वं पठसि किन्तु भवान् पठति महिला भवति चेत् भवति त्वं पठसि भवती पठति इति तदपि सर्वनामेव भवान् पुल्लिङ्गे भवान् भवति अनन्तरं स्त्रीलिङ्गे भवती भवति भवान् तस्य रूपं किं भवति भवान् भवन्तौ भवन्तः भवान् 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 गायकः भवन्तौ गायकौ भवान् भवन्तौ भवन्तः गायकः गायकौ भवान् गायकः भवन्तौ गायकौ भवन्तः गायकाः स्पष्टम् अनन्तरं स्त्रीलिङ्गे किं भवति समानरीत्या स्त्रीलिङ्गे किं भवति स्त्रीलिङ्गे भवती गायिका भवती भवत्यौ भवत्यः नदी शब्दवत् भवति नदी नद्यौ नद्यः भवती भवत्यौ भवत्यः भवती गायति भवती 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 भवति भवती गायिका भवती गायिका भवती गायिका भवती गायिका भवत्यः गायिकाः भवती गायिका भवत्यौ गायिके विवचन सीता सीते गायिका गायिके भवती गायिका भवत्यौ गायिके भवती गायिका भवत्यौ गायिकाः भवती भवती भवत्यौ भवत्यः भवती गायिका भवत्यौ गायिके भवत्यः गायिकाः नदी नद्यौ नद्यः भवत्यौ गायिके भवत्यः गायिकाः पुनः पुनः अभ्यासं कुर्मः चेत् सम्यक् भवति अधिकतया वयं द्विवचनस्य प्रयोगमेव अधिकं न भवति इति कारणात् अतः कदाचित् दोषः भवितुम् अर्हति किन्तु सामान्यतया अस्माभिः ज्ञातव्यविषयः एव यदि सम्भाषणे न भवति तथापि श्लोकेषु द्विवचनस्य रूपं भवति एव वयं केवलम् अत्र सम्भाषणमेव इति न
किन्तु श्लोकपठनं भागवतं पठामः अनन्तरं रामायणं पठामः तदा एतत् द्विवचनरूपं सर्वम् अस्माभिः ज्ञातव्यविषयः एव अतः पुनः पुनः वयं कुर्मः चेत् केन कारणेन भिन्नभिन्नध्वनिः भवति अत्र ये भवति औ भवति बालिका भवति चेत् बालिके द्विवचने भवति गृहिणी भवति चेत् गृहिण्यौ भवति बालिके गायतः गृहिण्यौ गायतः तत्र तादृश किञ्चित् किञ्चित् भेदः भवति सर्वम् अभ्यासेन एव भवति किन्तु एकवचनं बहुवचनं तत्र वयं स्पष्टं भवामः तद् पर्याप्तम् अधिकतया सम्भाषणनिमित्तम् एकवचनं बहुवचनं यदा द्विवचनं भवति तत्र द्वयं योजयामः कष्टनिवारणं भवति अतः अस्माकम् अधिक अभ्यासः कुत्र भवितव्यम् एकवचने बहुवचने द्विवचननिमित्तं किं कुर्मः द्वयं शार्ट्कट् योजयित्वा बहिः आगच्छामः किन्तु तदपि ज्ञानं भवतु सामान्यतया एतत् सम्भाषणसमये वयं बालिके गच्छतः न वदामः बालिकाद्वयं गच्छति इति एव वदामः बालिकाद्वयं गच्छति महिलाद्वयं गायति सहजतया सम्भाषणे द्वयम् इति प्रयोगः स्पष्टम् इदानीं द्विवचनमपि वयं पठितवन्तः अनन्तरं मध्यमपुरुषः अपि पठितवन्तः अनन्तरं सर्वनामपदानां विषये अपि वयं पठितवन्तः सर्वं कस्मिन् स्तरे प्रथमाविभक्ति मध्ये अनन्तरं सर्वम् इदानीं क्रियापदानि सर्वक्रियापदानि कुत्र वर्तमानकाले एव लट् रूपाणि एव अहम् उक्तवान् तद् पुनः लट् रूपाणि अपि परस्मैपदिरूपाणि इत्युक्ते ती अन्तरूपाणि पठति लिखति खादति अन्य ते अन्तरूपाणि अपि भवन्ति तस्य नाम आत्मनेपदरूपाणि श्लाघते वन्दते वर्तते शोभते इति पदानि भवन्ति तद् वयम् अनन्तरं पठामः तदपि पठामः एतत् सर्वं पठित्वा एव वयं सप्तमपाठं प्रति गच्छामः वयं षष्ठपर्यन्तं वयं समाप्तं कृतवन्तः षष्ठपर्यन्तं समाप्तः इति अहं चिन्तयामि तृतीयाविभक्ति षष्ठपाठे अस्ति सप्तमपाठप्रवेशनात् पूर्वम् एतत् सर्वं सम्यक् दृढीकृत्वा अग्रे गच्छामः इदानीम् अस्माकं मध्ये वर्तमानकालस्य रूपाणि अनन्तरं भविष्यत्कालस्य रूपाणि अनन्तरं भूतकालस्य रूपाणि भूतकालस्य द्विविधरूपाणि एतद् लङ् रूपाणि अनन्तरं कृदन्तरूपाणि अनन्तरं प्रेरणा तस्य रूपाणि सर्वं किञ्चित् पुनः पुनः अभ्यासं कृत्वा इदानीं पुस्तकानि आगतानि अतः पुस्तकमपि स्वीकृत्य वयम् अभ्यासं कृत्वा तदनन्तरं सप्तमपाठे वयं प्रवेशं कुर्मः बहु दूरम् अस्ति अस्माकं परीक्षा तु जनवरी मासे एव अग्रिमवर्षे बहु कालः अस्ति इदानीं किञ्चित् अस्माकं फौण्डेशन् सम्यक् भवतु एतत् सम्यक् भवति चेत् तदनन्तरं परिचयः वा शिक्षा वा कोविदा वा सुलभं भवति अत्र अस्माकं ज्ञानं यद् बहु फौण्डेशन् किमपि एक उपरि भवनं भवतु फौण्डेशन् सम्यक् भवितव्यं फौण्डेशन् सम्यक् भवति चेत् उपरि बहु सुलभमेव भवति किन्तु फौण्डेशन् मध्ये तावत् अस्माकं सामर्थ्यं नास्ति अधिकभ्रमणम् अस्ति अभ्यासः नास्ति चेत् उपरि उपरि गमनेन किमपि अधिकलाभः न भवति भ्रमणस्य पर्सेण्टेज् इन्क्रीस् भवति अतः इदानीम् उत्तम अवसरः वयं प्राप्तवन्तः कोरोना कारणात् एकवर्षं वयं प्रवेशं पठितुम् अवकाशः प्राप्तः कदापि न अभवत् 6 मासे एव तदनन्तरं परिचयः तदनन्तरं शिक्षा तदनन्तरं कोविदा इति अग्रे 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 गच्छामः किन्तु एतस्मिन् वर्षे ईदृशं न अभवत् कारणं वयं जानीमः अतः एतस्य सदुपयोगो भवतु अतः वयमपि किं कुर्मः इदानीं वयमपि क्रमेण ईदृशमेव कृतवन्तः कारणं वयं ज्ञानम् आसीत् सर्वं कदा कोरोना बहिः गच्छति इति यस्य कस्यापि ज्ञानं नास्ति इति कारणात् वयं वेगेन न गतवन्तः इदानीं एक पद्धतिरीत्या अपि एव अस्माकं पाठः भवति अतः अत्र वयं एकैकं दृढीकृत्वा प्रथमं अत्र परस्मैपदी धातूनां विषये लट् लोट् लङ् लृट् चत्वारि सर्वम् अभ्यासं कृत्वा तदनन्तरम् आत्मनेपदीरूपाणामपि ते अन्तः ईदृशमेव भवति सेवते सेवेते सेवन्ते वन्दते वन्देते वन्दन्ते इति अन्य रूपाणि भवन्ति आत्मनेपदी रूपाणि
तत्रापि अभ्यासं तत्रापि पुनः आत्मनिर्वृत्तिरूपाणामपि वर्तमानकालः लट् भवति तस्यपि लोट् रूपाणि भवन्ति अनन्तरं लिट् रूपाणि भवन्ति लङ् रूपाणि भवन्ति सर्वम् अभ्यासं कृत्वा वयम् अग्रे गच्छामः कष्टमिति न चिन्तयतु सुलभमेव अत्र ति अन्तः भवति तथा ते अन्तः भवति अनन्तरं टेम्प्लेट् समानमेव भवति अनन्तरम् इदानीं एकः विषयः अग्रिमसप्ताहे यदा अस्माकं वर्गः भवति तदा अहम् अन्म्यूट् करोमि एकैकः किञ्चित् सर्वे एकसमये भाषणं करोति चेत् तद् न श्रूयते अतः एकैकः प्रश्नं पृच्छतु तत्र सन्देहः अस्ति चेत् सन्देहनिवारणं भवति सन्देहः कदा भवति यदा वयम् अभ्यासं कुर्मः तदा एव सन्देहः भवति यः अभ्यासं न करोति तस्य किमपि सन्देहः न भवति सर्वं सुखमयमेव भवति अत्र उपविशामि यदा सुन्दरकुमारमहोदयस्य उपन्यासः भवति तदा शृणोमि तदा कार्तिकेयस्य उपन्यासं शृणोमि इति भवति चेत् सन्देहः न भवति इतः परम् ईदृशं भवितुं न अर्हति केवलं हस्ते पुस्तकमस्ति इदानीं वयं कियत् प्रथमविभक्तिविषये वयं सर्वं दृष्टवन्तः अग्रिमवर्गे वयम् एतेषामेव द्वितीयविभक्ति रूपाणि पुनस्मानरीत्या कुर्मः द्वितीयविभक्ति रूपाणि अपि वयम् अत्र एकवचन अनन्तरं बहुवचन रूपाणि वयं दृष्टवन्तः द्वितीयविभक्ति मध्ये बालकः अस्ति माता बालकं पृच्छति बालकम् इदानीं द्वितीयविभक्ति अनन्तरं बालकः तिष्ठति बालकः बालकं भवति द्वितीयविभक्ति एकवचने इदानीं केवलम् एकः बालकः न खादति बालकाः खादन्ति माता बालकान् आह्वयति अतः इदानीं द्वितीयविभक्ति बहुवचने कान् कान् श्रूयते बालकः बालकान् युवकः युवकान् अध्यापकः युवकं पृच्छति अध्यापकः युवकान् पृच्छति इति द्वितीयविभक्ति रूपाणि भवन्ति पुनः तत्रापि पुल्लिङ्गेपि एकवचनम् अकारान्त पुल्लिङ्गः भवति सर्वत्र एकवचनं द्विवचनं बहुवचनं तु पर्मनेण्ट् अनन्तरं तत्र पुनः अत्र अकारान्त पुल्लिङ्ग अनन्तरं ह्रस्व इकारान्त पुल्लिङ्ग दीर्घ ईकारान्त न भवति पुल्लिङ्गे स्त्रीलिङ्गे एव भवति अतः ह्रस्व पुल्लिङ्ग ह्रस्व अकारान्त पुल्लिङ्ग भवति तादृशमेव दीर्घ आकारान्त पुल्लिङ्ग पदानि सन्ति बहु विरलाः तत्र वयम् इदानीं प्रवेशं न कुर्मः तस्य आवश्यकता इदानीं नास्ति यदा भवन्तः पण्डिताः भवन्ति तदा तत्र वयं प्रवेशं कुर्मः इदानीम् आरम्भस्तरे पुल्लिङ्गे ह्रस्व अकारान्त पुल्लिङ्गशब्दानां प्रयोगः अनन्तरं ह्रस्व इकारान्त पुल्लिङ्गशब्दानां प्रयोगः उदाहरणार्थं मुनिः ऋषिः कविः कपिः इति तेषाम् अनन्तरं ह्रस्व उकारान्त पुल्लिङ्गशब्दानां गुरुः शम्भुः इति पुल्लिङ्गशब्दानां अनन्तरं ऋकारान्त पुल्लिङ्गशब्दानां उदाहरणार्थं पिता नेता भ्राता ईदृशशब्दानाम् अभ्यासं वयं कुर्मः अनन्तरम् अत्र स्त्रीलिङ्गे इदानीं वयं द्वितीयविभक्तिमध्ये किञ्चित् वयं पठितवन्तः यावत्पर्यन्तं समयः अस्ति तावत्पर्यन्तं वयम् अत्र पश्यामः अत्र बालक अकारान्ते किं भवति एकवचने बालकं यदा शब्दः भवति चेत् रामः रामो रामाः रामं रामो रामान् टेम्प्लेट् अकारान्त पुल्लिङ्गशब्दस्य राम एव टेम्प्लेट् रामः रामो रामाः रामं रामो रामान् आग एकपदमेव रामः एकपदं रामान् एकपदं पद अभ्यासस्य अपेक्षया एक वाक्यस्तरे अभ्यासं करोति चेत् सुलभं भवति गुरुः बालकं पृच्छति गुरुः बालकान् पृच्छति स्पष्टं भवति अतः बालकः बालकं बालकौ बालकान् इति कण्ठस्थीयं कुर्मः चेत् तत्र बालकान् उपयुज्य वाक्यं रचयितुं वयम् असमर्थाः भवामः अतः अस्माकम् अभ्यासः वाक्यस्तरे भवतु पदस्तरे ज्ञानं भवतु
पदत्रये अधिक अभ्यासं कुर्मः चेत् सम्भाषणार्थं बहु लाभाय न भवति। स्पष्टम्? इदानीं वयं कुत्र स्मः? अकारान्त पुल्लिङ्गे द्वितीयाविभक्तिमध्ये एकवचने इन् श्रूयते, अनन्तरं बहुवचने इन् श्रूयते। रामं रामान्, बालकं बालकान्, युवकं युवकान् इति भवति। अनन्तरं ह्रस्व इकारान्ते किं भवति पुल्लिङ्गे? कवि कविः कवी कवयः, कविं कवी कवीन्। पुनः अत्रापि नका इन्नेव श्रूयते बहुवचने। अत्र इन्नेव अकारान्तवत् इकारान्तपि कविं, महाराजः कविं पृच्छति, महाराजः कवीन् पृच्छति। महाराजः मुनिं नमति। एक मुनिः आगतवान्, महाराजः मुनिं नमति, महाराजः मुनीन् नमति। मुनिः मुनि मुनीन्, अत्र मुनिं मुनि मुनीन् द्वितीयाविभक्तिमध्ये। प्रथमाविभक्तिमध्ये किं भवति? मुनिः मुनि मुनयः। द्वितीयाविभक्तिमध्ये मुनिं मुनि मुनीन्, मुनीन् नमति, मुनिं नमति, मुनीन् नमति। पुनः अत्र नकारः एव श्रूयते पुल्लिङ्गे। अनन्तरं गुरु, गुरुं नमति, गुरून् नमति। अहं गुरुं नमामि, अहं गुरून् नमामि। अत्र इन् श्रूयते बहुवचने। अनन्तरं द्विवचने किं भवति? गुरुं गुरु तावदेव। यदा प्रथमाविभक्तिमध्ये द्विवचने भवति सर्वदा द्वितीयाविभक्तिमध्ये समानरूपं स्वीकरोति, रूपपरिवर्तनं न भवति। द्विवचने प्रथमाविभक्तिरूपमेव द्वितीयाविभक्तिरूपम्। అది పుల్లింగ రూపం భవతు అథవా స్త్రీలింగ రూపం భవతు అథవా నపుంసకలింగ రూపం భవతు, అది అకారాంత భవతు ఇకారాంత భవతు ఉకారాంత కేమపి భవతు। ద్వివచనే ప్రథమావిభక్తి రూపం అనంతరం ద్వితీయావిభక్తి రూపం సమానం భవతి। इदानीं पुनः ऋकारान्त, ऋकारान्त मध्ये किं भवति? पुनः अन्ते श्रूयते, नकारान्त श्रूयते। बालकः पितरं नमति, बालकः पितॄन् नमति। बालकः पितॄन् ऋकारान्त। पिता पितरौ पितरः, पितरं पितरौ पितॄन्। बालकः पितरं नमति, बालकः पितरौ नमति, बालकः पितॄन् नमति। अंद बहुवचने इन् पुल्लिङ्गे श्रूयते। तद् कुत्र? द्वितीयाविभक्ति बहुवचने। द्वितीयाविभक्ति बहुवचनं। यदा बहुवचनम् इत्युक्ते प्रथमाविभक्ति बहुवचनं भवति, द्वितीयाविभक्ति बहुवचनं भवति, तृतीयाविभक्ति बहुवचनं भवति, चतुर्थी बहुवचनं, पंचमी बहुवचनं, षष्ठी बहुवचनं, सप्तमी बहुवचनं, सर्वत्र बहुवचनं भवति। इदानीं वयं क्रमेण गच्छामः। इदानीं वयं प्रथमाविभक्ति सर्वं वयं समाप्तं कृतवन्तः। इदानीं वयं द्वितीयाविभक्ति मध्ये स्मः। द्वितीयाविभक्ति मध्येपि एकवचनं द्विवचनं बहुवचनं। द्वितीयाविभक्ति मध्ये एकवचन द्विवचनस्य अधिक अभ्यासः न आवश्यकः। केन कारणेन प्रथमं द्विवचनम् अधिक विरलः भवति। पुनः द्विवचनरूपम् अनन्तरं प्रथमाविभक्ति द्विवचनरूपं द्वितीयाविभक्ति द्विवचनरूपं समानं भवति। अस्तु, अत्र पुल्लिङ्गे इन् श्रूयते। स्त्रीलिङ्गे किं भवति? सीता सीते सीताः, सीतां सीते सीताः, सीतां सीते सीताः। आकारान्त स्त्रीलिङ्गे द्वितीयाविभक्ति मध्यौ केवलम् अत्र एकवचने एव रूपपरिवर्तनं भवति। सीता तिष्ठति, माता सीताम् आह्वयति। सीता एका बालिका, सीता तिष्ठति, माता सीताम् आह्वयति, अथवा बालिका तिष्ठति, माता बालिकाम् आह्वयति। अत्र किं भवति? केवलम् एका बालिका न, बालिकाः क्रीडन्ति, माता बालिकाः आह्वयति। इदानीं पश्यतु, बालिकाः प्रथमाविभक्ति मध्ये बहुवचनरूपमपि बालिकाः एव। इदानीं द्वितीयाविभक्ति मध्ये अपि बहुवचनरूपं बालिकाः एव। बालिकाः पठन्ति, माता बालिकाः आह्वयति। बालिकाः पठन्ति प्रथमाविभक्ति बहुवचनवाक्यम्। इदानीं माता बालिकाः आह्वयति बहुवचनवाक्यं, किन्तु बालिकाः इदानीं
कर्म भवति इति कारणात् द्वितीयाविभक्तिरूपम्। अतः प्रथमाविभक्तिरूपं द्वितीयाविभक्तिरूपं समानं भवति आकारान्त स्त्रीलिङ्गे। वयं कथम् अवगच्छामः एतत् पदं प्रथमाविभक्ति मध्ये अस्ति वा अथवा एतत् पदं द्वितीयाविभक्ति मध्ये अस्ति वा इति वयं कथं ज्ञातुं शक्नुमः? सुलभमेव। तस्य कार्यं किं वाक्ये इति पश्यतु। तत् पदं कर्तृपदं भवति चेत् प्रथमाविभक्ति मध्ये अस्ति, तत् पदं कर्मपदं भवति चेत् तद् द्वितीयाविभक्ति मध्ये अस्ति। यद्यपि रूपं समानं तथापि तस्य वाक्ये कार्यं दृष्ट्वा वयं वक्तुं शक्नुमः प्रथमाविभक्ति मध्ये अस्ति वा अथवा द्वितीयाविभक्ति मध्ये अस्ति वा इति। कथं जानीमः? पदं कर्तृपदं भवति चेत् तद् प्रथमाविभक्ति मध्ये भवति, तत् पदं कर्मपदं भवति चेत् द्वितीयाविभक्ति मध्ये भवति। स्पष्टम्? अतः बालिका बालिकाम् आह्वयति, बालिकाः आह्वयति, आकारान्तस्त्रीलिङ्गे। अनन्तरम् ईकारान्तस्त्रीलिङ्गे भेदः भवति। ईकारान्तस्त्रीलिङ्गे किं भवति? नदी नद्यौ नद्यः, नदीं नद्यौ नदीः। अहं नदीं पश्यामि, अहं नदीं नमामि। गंगा नदी अस्ति, सर्वे जनाः नमन्ति। अहं नदीं नमामि, किन्तु पार्श्वे पार्श्वे नद्यः त्रयः भवन्ति चेत्, नदी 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 नद्यः भवन्ति चेत् वयं अहं नदीं नमामि, अहं नदीः नमामि, अहं नदीः नमामि। स्पष्टम्? अहं नद्यौ नमामि। केन कारणेन? अत्र द्विवचने रूपपरिवर्तनमेव न भवति। नदी नद्यौ नद्यः। अनन्तरं पुनः नदीं नद्यौ नदीः, नद्यौ समानं भवति। स्पष्टम्? अतः इदानीं ईकारान्तस्त्रीलिङ्गे किं भवति? नदीं नदीः, कूपीम् अहं कूपीं क्रीणामि, अहं जलकूपीं क्रीणामि, अहं जलकूपीः क्रीणामि। माता क्षीरकूपीं क्रीणाति, माता क्षीरकूपीः क्रीणाति। बृहत् गृहम्, अतः केवलम् एककूपी पर्याप्तं न, अतः पञ्च भवति चेत् कूपीः, पञ्चकूपीः क्रीणाति इति रूपं भवति। एतत् सर्वं कथं साध्यं भवति? अभ्यासेन एव। अहं पुनः पुनः वदामि, एक भाषायाः ज्ञानं कदा भवति? अभ्यासेन एव भवति। बालकः वयं सर्वे तादृशमेव कृतवन्तः। वयं केवलम् एकवर्षं वर्षद्वयम् इति न, 3 वर्षं वा 4 वर्षं वा वयं श्रुतवन्तः। तदनन्तरमेव शिशोः मुखात् बालकस्य मुखात् वाक्यम् आगतम्। अतः झटिति एकदिने किमपि न भवति। तन्निमित्तम् अहं वदामि, पुनः पुनः अभ्यासं कुर्वन्तु। वयं शिशवः न, वयम् इदानीं ज्येष्ठाः। अतः वाक्यं कथं वक्तव्यम् इति वयं सामर्थ्यं प्राप्तवन्तः। अतः एकभाषां वयं जानीमः इति कारणात् अन्यभाषायाः ज्ञानं बहु सुलभं भवति। अतः किन्तु सुलभं कदा भवति? अभ्यासेन एव भवति। अभ्यासं विना प्रार्थयामः चेत् यदा कदापि सरस्वती अत्र अस्माकं पुरतः आगत्य अस्माकं जिह्वायां लिखति, कालिदासः भवति चेत् वयं सर्वे कालिदासः वा न? अतः अस्माभिः प्रयत्नः करणीयः। प्रयत्नेन विना कार्यं सिद्धं न भवति। अतः कृपया एतत् सर्वम् इदानीं लिखतु। कूपीं कूपीः, नदीं नदीः, जलकूपीं जलकूपीः, हस्तघटीं हस्तघटीः, अहम् हस्तघटीं क्रीणामि, अहम् हस्तघटीः क्रीणामि। ईदृशं शतवाक्यानि वदति चेत् तदनन्तरं सुलभं भवति। एकवारमेव कार्ये किमपि उक्तवान्, तत् तावदेव भवति। अतः अभ्यासं कुर्वन्तु। अतः ईकारान्त स्त्रीलिङ्गे एकवचने इन् श्रूयते। कूपीं क्रीणामि, जङ्गमदूरवाणीं क्रीणामि, हस्तघटीं क्रीणामि, घटीं क्रीणामि इति भवति। द्रोणीं क्रीणामि, द्रोणीं नयामि, द्रोणीम् आनयामि। अहं द्रोणीः आनयामि, जलम् अधिकम् आवश्यकम्। अहं द्रोणीः आनयामि, अहं द्रोणीः नयामि, अहं द्रोणीः क्रीणामि इति रूपं भवति द्वितीया विभक्ति बहुवचने। अनन्तरम् अत्र ह्रस्व भवति।
मतिः मती मतयः मतिं मती मतीः समान ईकारान्तवत् अत्रापि भवति श्रुतीः श्रुतीः पृच्छामि अहं श्रुतिं पृच्छामि श्रुति एका बालिका नाम अहं श्रुतिं पृच्छामि अहं श्रुतीः पृच्छामि ईकारान्त स्त्रीलिङ्गवत् द्वितीयविभक्ति बहुवचने ह्रस्व इकारान्त स्त्रीलिङ्गस्य अपि रूपं भवति पुनः उकारान्त पदं धेनुः अहं धेनुं नमामि अहं धेनूः नमामि धेनुः अस्ति धेनुः अस्ति धेनुः अस्ति धेनवः सन्ति अहं धेनुं नमामि अहं धेनूः नमामि ईकारान्तवत् अत्र उकारान्तः भवति अहं धेनुं क्रीणामि अहं धेनूः क्रीणामि अत्र गोपालः धेनुं नयति गोपालः धेनूः नयति इति कल्पनां कृत्वा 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 वाक्यानि वदन्तु लेखने अधिक समयः गच्छति किन्तु मुखात् एकं वाक्यं वदामः चेत् सेकेण्ड् एव भवति अतः पुनः पुनः वाक्यानि वदन्तु तदा दृढीकरणं भवति इदानीं दृष्टवन्तः अनन्तरं ऋकारान्ते मातृपदं माता बालकः मातरं नमति बालकः मातृः नमति पुल्लिङ्गे किं भवति बालकः पितरं नमति बालकः पितॄन् नमति नकारः श्रूयते अत्र स्त्रीलिङ्गे बालकः मातरं नमति बालकः मातृः विसर्गः एव भवति नकारः न श्रूयते बालकः मातृः नमति मातरं मातृः स्वसारं स्वश्रीः इति रूपाणि भवति मातृः स्वश्रीः इति रूपाणि अनन्तरम् अत्र पुनः नपुंसकलिङ्गे किं भवति समानं भवति अत्र नपुंसकलिङ्गे वैशिष्ट्यं किम् इत्युक्ते प्रथमाविभक्ति अनन्तरं द्वितीयाविभक्तिरूपाणि समानं भवति वनं वने वनानि वनं वने वनानि फलं फले फलानि फलं फले फलानि फलं सुन्दरम् अस्ति फलम् आनयतु भवान् फलम् आनयतु फलानि सुन्दराणि भवती फलानि आनयतु फलानि सुन्दराणि प्रथमाविभक्ति मध्ये अस्ति इदानीं फलानि आनयतु द्वितीयाविभक्ति फलानि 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 एव भवति तदा फलं फलम् एव भवति फलं खादतु भवान् फलं खादतु फलमेव अनन्तरं फलानि फलम् अत्र समीपे अस्ति प्रथमाविभक्ति फलमेव समीपे फलम् अस्ति समीपे आम्रफलम् अस्ति भवान् आम्रफलं खादतु इदानीं द्वितीयवाक्ये आम्रफलं द्वितीयाविभक्ति मध्ये अस्ति कारणं किं कर्मफलं किं खादति आम्रफलं खादति किं खादनीयम् आम्रफलं खादनीयम् इदानीं सीसन् अपि अस्ति आम्रफल सीसन् अतः नपुंसकलिङ्गे प्रथमाविभक्ति मध्ये यानि रूपाणि सन्ति तानि रूपाणि एव द्वितीयाविभक्ति मध्ये स्पष्टम् इदानीं नामपदानां विषये वयं पूर्णज्ञानं प्राप्तवन्तः पुनः अत्र सर्वनामपदानि भवन्ति सर्वनामपदानि पुनः पुल्लिङ्गे पुल्लिङ्गे सर्वनामपदं वयं जानीमः सः दूरे एषः समीपे सः तं सः क्रीडति तम् आह्वयतु सः किं भवति तं भवति सः क्रीडति सः क्रीडति सः क्रीडति ते क्रीडन्ति अत्र ते क्रीडन्ति तान् आह्वयतु अत्र पूर्वं यदा नामपदेषु अन्ते इन् श्रूयते तादृशं सर्वनामपदे अपि इन् श्रूयते